అనేకరంబం ప్రసాద్ గారి గంపించిన శ్రీ సూర్యాష్టకం ఆలపిస్తున్నాను ಬಂಧುమిత్రులందరికీ నమస్కరిస్తున్నా ఆదిదేవ నమస్తుభ్యం ప్రసీద मम భాస్కర దివాకర నమస్తుభ్యం ప్రభాకర నమోస్తుతే సప్తస్వర్ధ మారుఢం प्रचण्डं कस्य पात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुञ्च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारां महातेज प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाधां ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रवेद्दिने सप्तजन्म भवेद्रोगी। जन्मजन्मदरिद्रता स्त्रीतैलमधुमांसानि ये च्यदन्ति रवेद्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकञ्च गच्छति इति श्रीसूर्याष्टकं समाप्तम्